हरि ओं नमस्कारः। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतं। सर्वेभ्यः नमः। वयं युगपुरुषः श्रीमदरविन्दस्य साधनाचरितं तस्य जीवनविशेषान् तत्र वयं ज्ञातुं प्रयत्नं कुर्वन्तः स्मः। इदानीं ज्येष्ठाः केचन प्रमुखाः श्रीमदरविन्दं मिलित्वा कीदृशम् अनुभूतिं प्राप्तवन्तः इति विषये चर्चा प्रचलति। अत्र पाठः प्रचलति। तर्हि गतसप्ताहे के.एम्. मुन्शी इति भारतीयविद्यालयानां संस्थापकः, तदानीन्तन केन्द्रीयमन्त्री श्रीमदरविन्दं मिलितवान्। बहुपूर्वं तत्र बरोडा नगरे श्रीमदरविन्दस्य शिष्यः अपि आसीत् के.एम्. मुन्शी महोदयः। तयोः सम्भाषणे विद्याविषये कथं जातीयविद्याविधानं कथम् आनेतव्यम् इत्यादि विषये चर्चा स्वल्परूपेण जाता। सारांशं वयं गतसप्ताहे दृष्टवन्तः। इदानीं किञ्चित् अग्रे गत्वा तत्र मतम् आध्यात्मिकता इति विषये अत्र चर्चारूपेण प्रचलत् अस्ति। अत्र अस्माकं मतातीतं लौकिकं राज्याङ्गम् इति कृत्वा तत्र अस्माकं विधानानि अतिरिक्तानि एव भवेयुः, इत्युक्ते मतसम्बन्धी न भवेत् किल इति मुन्शी महोदयस्य कथनमासीत्। तर्हि मतम् इत्युक्ते कश्चन विश्वासः, सः एकः मार्गः, परन्तु मया तु तद्विषये किमपि न उक्तम्। प्रतिव्यक्तिः अन्तरङ्गस्य विषये चिन्तनीयम् इति मया उक्तम्। आध्यात्मिकतायाः मतस्य च सम्बन्धः नास्ति इति श्रीमदरविन्दः वदन् अस्ति। अत्र किमपि राज्याङ्गविरुद्धमपि नास्ति। एषा स्थितिः कथम् आगता इत्युक्ते आङ्ग्लेयानां विद्याविधानेन अस्मासु स्वातन्त्र्यताभावः नष्टः, स्वतन्त्रतया आलोचना एव नष्टा। यतः ते तथा पाठ्यांशान् कृतवन्तः, युवकाः अपि तदेव पठित्वा तेषां दासाः एव अस्माभिः भवितव्यम् इति युवकाः अपि तदा एव अनुसृतवन्तः। दासभावम् एव अस्माकं युवकेषु तदा आसीत्। अतः स्वतन्त्रभावाः विकसिताः भवेयुः। तदर्थं जातीयकलाशालाः संस्थापिताः। तावदेव न, सर्वकारविद्यालयानां निषेधः, न्यायालयानां बहिष्करणं, सर्वकारसंस्थाः अवगणीय तत्र स्वायत्तसंस्थानां संस्थापनम् इत्येतैः सर्वकारविमुखतादर्शनाय क्रियमाणे त्रिमुखव्यूहे जातीयकलाशालायाः अन्यतमाः इति। तथा किं कृतवन्तः इति, तत्र न्यायालयानां बहिष्करणं कृतवन्तः, सर्वकारविद्यालयानां निषेधं कृतवन्तः, तत्र जातीयकलाशालायां स्थापनं कृतवन्तः। एतत् सर्वमपि तत्र किमर्थम् इत्युक्ते युवकेषु स्वतन्त्रभावना, तत्र तेषां विषये, स्वदेशस्य विषये स्वतन्त्रेण ते चिन्तयेयुः इति। तदर्थम् अस्माभिः प्रयत्नः करणीयः। अस्माकं जातीय विद्याविधानविषये, रचनाविषये तत्र भवतः सन्देशं तु वयं स्वीकुर्वन्तः एव स्मः इति सः वदति। तर्हि
तत्र इतोपि तत्र कथं ते केवलं केषुचित् विश्वासेषु सिद्धान्तेषु च दृष्टिं कुर्वन्तः सन्ति। एषा धारणा अस्माकम् अत्युत्तमजीवनमूल्यानि नाशयति। एतत् अतिक्रान्तुं किमपि सूचयन्तु भवन्तः इति मुन्शीमहोदयस्य अत्र प्रश्नः आसीत्। इत्युक्ते किमर्थम् इत्युक्ते यूनां व्यवहारे अत्यन्तविपरीतधारणा अन्तर्गता अस्ति। ते सर्वदा अस्मान् अनुसर्तुं सिद्धाः न सन्ति इति। तदा श्रीमदरविन्दः अपि तद् अङ्गीकृतवान्। आम्, एषा धारणा अतिक्रान्तव्या एव, परन्तु अस्माकम् औन्नत्यं केचन नीचं कुर्वन्ति चेदपि अल्पतां न अनुभवन्तः सन्ति। तत् न भवेत्। इतिहासे एतादृशाः घटनाः आयान्ति यान्ति, आगच्छन्ति गच्छन्ति। अतः मुन्शीमहोदय, अस्माकं तु मुख्योद्देशः ध्येयः तु अस्माभिः रक्षणीयः, तत् अनुसरणीयमेव। प्रपञ्चे सर्वस्यापि इत्युक्ते राष्ट्रस्यापि स्वकीयं विशिष्टं लक्ष्यम् एकं भगवान् निर्दिशति। तथैव अस्माकं देशस्यापि लक्ष्यं वर्तते। तल्लक्ष्यसाधनां साधनदिशा अस्माभिः अस्माकं यूनां निर्माणं कर्तव्यं। देशस्य कश्चन आत्मा अस्ति। देशस्य देशम् उद्दिश्य भगवतः काचित् अपेक्षा भवति। तथा एव अस्माकं राष्ट्रस्यापि। ततः तत् किम् इति ज्ञात्वा तत् ज्ञातुं तत् साधयितुं युवानः प्रेरितव्याः इति। अतः तदर्थम् अस्माकं जीवनम् आध्यात्मिकप्रेरणया पूर्णं भवेत्। तथा अस्माकं जीवितुम् अस्माकं युवानः शिक्षणीयाः, तथा जीवितुम् अस्माकं युवकाः शिक्षणीयाः। तेषां जीवनं सर्वस्वमपि इत्युक्ते विद्या, धनं, ज्ञानम्, आत्मा, मनः, प्राणः, शरीरं च इति सर्वं देशमातुः कृते समर्पणीयं। तथा समर्पयितुं ते संसिद्धाः यथा भवेयुः तथा करणीयं। देशस्य स्वातन्त्र्यप्राप्तिः इति एकं सोपानं। सत्यम्, इदानीं तु देशस्वातन्त्र्यमिति कृत्वा एव तत्र विचारः भवतु, तथा भवतु। अनन्तरं देशस्वातन्त्र्यमपि लभ्यते, तस्य अनन्तरं किम्? अतः इदानीम् एतदेकं सोपानम् इति सूचयति। परन्तु तस्य पोषणम् अपरं सोपानम्। तत्र प्राप्तस्य स्वतन्त्रस्य रक्षणं पोषणं। विश्वे भारतदेशेन स्वस्य विशेषः रक्षणीयः। तत्र मुन्शीवर्या प्रपञ्चः अचिरकाले बह्वीषु समस्यासु प्रविशन् अस्ति। तासां समस्यानां परिष्कारं तु भारतदेशः एव दर्शयितुं शक्नोति। अतः तदर्थं सिद्धता तु भवितव्या। तत् कुत्र अस्ति इत्युक्ते तत् रहस्यं भारतदेशस्य आत्मनि एव अस्ति। तदर्थमेव वदन्ति योगस्थः कुरु कर्माणि इति वचनमेव तस्य आधारः। चिरात् भारतदेशेन एतद् रहस्यम् आत्मनि गोपितमस्ति। इदानीं योगस्थः सन् जीवनम् अभ्यसति चेत् कस्मिन् समये किं करणीयम् इति स्वयमेव जानाति इत्यादिकम् अस्माभिः यूनां कृते पाठनीयम् अस्ति इति मुन्शीमहोदयस्य सूचनां स्वीकृत्य श्रीमदरविन्दः अपि युवान् उद्दिश्य किञ्चित् भाषणरूपेण उक्तवान् इति। नूतनप्रपञ्चस्य सृष्टिकर्तारः युवानः एव। स्वस्थाने एव भवन्तः सीमिताः सङ्कुचिताः भवन्तः न भवन्तु। प्रान्तीयतां भाषां तथा नागरिकतां संस्कृतिं च परिरक्षन्तः एव देशसौभाग्याय परिश्रमं कुर्वन्तु। अन्ते मानवजातेः श्रेयः मनसि निधाय विश्वजनीनताम् अभ्यस्यन्तु। तदेव अतः जातेः
सिद्धिः इति तत् मनसि स्थापनीयम् इति श्रीमदरविन्दस्य कथनं। तत्र दृढम् एकं विषयं तु स्मरन्तु, तत्र तत् भौतिकेन भवान् न केनापि सम्बद्धः, परन्तु आध्यात्मिकतया सर्वं भवानेव। अद्भुतः विषयः एषः। यदि मेटीरियल्ली पश्यति भवतः अन्येन केनचित् अपि सम्बन्धः न स्यात्, भवतः एव भवतः कृते एव भवतः जीवनं स्यात्, किन्तु आध्यात्मिकताविषये यदि चिन्तयति सर्वं भवानेव इति विचारः तु ज्ञातव्यः अस्ति। आर्याणां विचारधाराम् अनुशासनशीलत्वं जीवनविधानं च अवगम्य जीवतु। आत्मनि एव शाश्वतम् अमोघं बलम् अस्ति। बाह्य स्वातंत्र्य रक्षणाय आत्मनः स्वराज्यं जेतव्यम्। तत्र जगन्माता आदिपराशक्तिः भवतः आराधनाय निरीक्षते। स्वराज्यं स्वराज्यम् इत्युक्ते अन्तः या शक्तिः अस्ति तस्याः तत्र अभिज्ञानम् अस्माभिः प्राप्तव्यम्। भवते पर्याप्तमात्रा शक्तिं दातुं सा माता सज्जा अस्ति। भवान् भवती विद्यमानौ अहङ्कार ममकारो देशमातुः कृते समर्पयतु। तत्र मम देशः इति, तत्र अहम् एतद्देशीयः इति एषा भावना भवतु। तदा एव भवन्तः तत्र सकलरङ्गेषु अपि भवान् विकसितः भवति। जातेः प्रगत्यै प्रपञ्चश्रेयसे अपेक्षितं सर्वं समायाति। नूतन मानव जातेः जागरणाय यथोचितां कृषिं कुर्वन्तु, सर्वं सिद्ध्यति सेत्स्यति इत्यपि अरविन्दः श्रीमदरविन्दः विद्यार्थिः उद्दिश्य युवान् उद्दिश्य एवं मुन्शी महोदयस्य प्रार्थनेन एतत् उक्तवान् इति। अनेन एतयोः सम्भाषणमपि समाप्तम्। स्वस्ति। जयतु जयतु भारतं, जयतु जयतु संस्कृतम्।